शीघ्रमेव कल्याणयोग्यता सिद्ध्यर्थं यजमानस्य जातकरीत्या गोचाररीत्या रविग्रहपूर्वक शुक्रग्रहसहित शनैश्चरग्रहपूर्वक राहुग्रहदोषपरिहारद्वारा शीघ्रमेव कल्याणयोग्यता सिद्ध्यर्थम् अन्तःशत्रुबहिःशत्रुनिर्मूलनद्वारा शारीरिकमानसिक आत्मधैर्यस्थैर्यसिद्ध्यर्थम् अभयाञ्जनेयस्वामिदेवता परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम् उमापार्थिवेश्वर स्वामिदेवता परिपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थम् यजमानस्य सङ्कल्पितप्रकारेण स्वामिनः आज्ञयानुसारेण अनुलोम विलोम प्रणव व्याहृतबीज संपुटिता कन्यापाशुपतमन्त्रसहित शतधा विभक्तनमकमन्त्रैश्च चमकानुवाकेन कन्यापाशुपत एकवाराभिषेचनाख्यं कर्म करिष्ये। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो जोसामादित्यः परमवृधस्य एष रुद्रो देवताग्निकृतजन्मायामिष्टकाजागो अभिषेचने विनियोगः। नमः शम्भवे जाग्नहोत्रात्मने अन्मुष्ठाभ्यां नमः। मजो भवे जादर्शपौर्णमासात्मने तर्जनेभ्यां नमः। नमः शङ्कराचार्यचातुर्मास्यात्मने मध्यमाभ्यां नमः। मयस्कराय निरूढविबन्धात्मने अनामिकाभ्यां नमः। नमः शिवाय ज्योतिष्टोमात्मने कनिष्ठिकाभ्यां नमः। शिवतराय सर्वयज्ञकृत्वात्मने करतरकरपृष्ठाभ्यां नमः। नमः शम्भवे जाग्निहोत्रात्मने हृदयाय नमः। मजो भवे जादर्शपौर्णमासात्मने दर्शे स्वाहा। नमः शङ्कराचार्यचातुर्मास्यात्मने शिखादेविषड् मयस्कराय निरूढविबन्धात्मने कवचाय हुं। नमः शिवाय ज्योतिष्टोमात्मने नेत्रत्रयाय वपुषड् शिवतराय सर्वयज्ञकृत्वात्मने अस्त्राय भडु। भूर्भुवस्सुवरोमति दिग्बन्धः ध्यानम्। ॐ मापातारणभस्तरान्दभुवन ब्रह्माण्डमाविस्फुरज्योतिस्फाटिकमोलमौलमलसत्पूर्णेन्दवान्दान्तैः अस्तोकाप्रथमेकमीशमनिशौलत्रानुवादाञ्जबन्ध्यारेदीक्षतसिद्धये ध्रुवपदं विप्रोभिषिञ्चेत् शिवम्। ब्रह्मा भव्यात्मदेहाभरितहिमरुचाभासमाना भुजङ्गैः कण्ठे कालाः कवर्गाः कलितशिखराश्चण्डकोदण्डहस्ताः त्रिरक्षा रुद्राक्षमाला सुललितवपुषः शाम्भवा मूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मकं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ सद्योजातं प्रपद्यामि, आसनं समर्पयामि। सद्योजाताय वै नमो नमः। पादयोः पाद्यं समर्पयामि, पादयोः पाद्यं समर्पयामि। भवे भवेनाच भवे भवस्व मां। हस्तयोः अर्घ्यं समर्पयामि। भवोद्भवाय नमः। मुखे आचमनीयं समर्पयामि। वामदेवाय नमः। स्नानम्। आपोहिष्ठामयो भवस्तान ऊर्जे दधातना महेरणाय रक्षसे यो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षजानतिन्वथ आपो जनगधानः। ॐ नमो भगवते रुद्राय। ॐ नम ॐ भूः ॐ भुवः ॐ स्वः ॐ मावीरवी कन्या चन्द्राज सरस्वती वीरपत्नीभिनन्दात्। गृणते शर्मजगोंसद। ॐ नमस्ते रुद्रमन्यवोदोदयिषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा। ॐ भूः ॐ भुवः ॐ स्वाहा। ॐ मावीरवी कन्या चन्द्राज सरस्वती वीरपत्नीभिनन्दात्। जनाभिरक्षत्रगोशरणगोसजोषादुराधर्षं गृणते शर्मजगोंसद। ॐ या देशमादिमं बभूव देशनः। शिवाशकव्याजातमपजानो रुद्रमणया। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा। ॐ भूः ॐ भुवः ॐ स्वाहा। ॐ मावीरवी कन्या चन्द्राज सरस्वती वीरपत्नीभिन्धात्। ज्ञाभिरक्षत्रगोशरणगोसजोषादुराधर्षं गृणते शर्मजगोंसद। ॐ या ते रुद्रशिवा तनोरघोरा पापकाशिनी प्रजानस्तनुभासन्तमयागिनि छन्दाभिलाकशीः। ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा। ॐ भूः ॐ भुवः ॐ स्वाहा। ॐ मावीरवी कन्या चन्द्राज सरस्वती वीरपत्नीभिनन्दात्। ज्ञाभिरक्षत्रगोशरणगोसजोषादुराधर्षं गृणते शर्मजगोंसद। ॐ यामिथिङ्गिरसन्दहस्ते प्रभर्ष्यस्तवे शिवाङ्गिरवितराङ्गुरुमाहि कोशे पुरुषं जगत्। ऋग्वेदाथात्वागिरिषाच्छामलामहि। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्याजुक्ताजस्वस्पति ॐ यथा मत्सर्वमित्यगरक्षमो अध्यवोचनमक्ता प्रथमो रेभ्यो अहेकश्च सर्वान्यं भजन् सर्वाश्च आश्रयागधान्यः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्याजुक्ताजस्वस्पति वेदपत्नी ॐ असुविजत्ताम्बो अरुणोदभक्तस्वमङ्गलः ये देवागो रुद्राभितो दिक्षुश्रुतात्मः वैशाखोहेण एमहे। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादुत्तादुस्सरस्वती वीरपत्नी धिगन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते सन्मदकंसतु। ॐ असुव्यो वसर्पधनीरग्रीभो विलोहितः उदैनं गोपादृशन्दृशन्दुरहार्यः उदैनं मिश्राभूतादृष्टोर्लयाजनः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादुत्तादुस्सरस्वती वीरपत्नी धिन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते सन्मदकंसतु। ॐ नमो अस्तनीरग्रीवाजमहाक्षाजमेभजे अथो ये अस्तसत्त्वानोऽहं नमः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादित्राजस्सरस्वती वीरपत्नी धिन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते सन्मदकंसतु। ॐ प्रपञ्चधर्मरत्नभजोदात्मिकाद्याम् यास्तु देहस्तैषमपराधा भगवो मम। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादित्राजस्सरस्वती वीरपत्नी धिन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते धर्मजगोसद ॐ अवदत्यसमुक्तगोसहस्राक्षतदेशुधे यथीर्यसुर्याणां मुखाशिवोरस्वमना भव। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादित्राजस्सरस्वती वीरपत्नी धिन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते धर्मजगोसद। ॐ विद्यम्भनः विसंयोबाणवाग्मुत अनेहं नस्येषव आभुरस्य निषङ्गतिः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादत्तादत्तोत्पत्ति वीरपत्नी धिन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते धर्मजगोसद। ॐ या ते हेतुं मे सुष्ठुमहत्ते बभूवते धनुः तयास्मान् विश्वरत्नमजग्मजा परिभुजा। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादत्तादत्तोत्पत्ति वीरपत्नी धियन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते धर्मजगोसद। ॐ नमस्ते अस्मायुधाजानाददाय सुष्मे उभाभ्यामृते नमो बाहुभ्यां तव धन्वने। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादत्ताजस्सरस्वती वीरपत्नी धियन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते धर्मजगोसद। ॐ परिदेधं मनो हेतुरस्मान् वृणक्तु विश्वतः अथो जयषठस्तवारे अस्मन्निधेहि नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय परमेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ वावीरवे कन्यादुर्गाजस्सरस्वती वीरपत्नी ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते सम्मदिगं ॐ नमो हिरण्यवाहवे सेनान्ये दिशां गरुडजे नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां वदजे नमो नमः सस्मिञ्जराय त्रिशीरणे नमो नमोऽभ्यथादिव्याधिनेन्मानां वदजे नमो नमो हरिकेशाजोपवेदिने पुष्टानां वदजे नमो नमो भवस्य हेत्ये जगतां वदजे नमो नमो रुद्राय तदादिने क्षेत्राणां पतये नमो नमः सूताय हन्यागमनानां पतये नमो नमो रोहिताय स्तपतये लेखानां पतये नमो नमो मन्त्रिणे पाण्डिताय कण्ठानां पतये नमो नमो भवन्तये वारवस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दजते भक्तीनां पतये नमो नमः कृष्णवेदाय धावते सत्त्वनां पतये नमः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ पावीरवी कन्यादित्ताजस्सरस्वती धिन्धाद् ज्ञाभिरक्षत्रगोषरणगोषरोषादुराधर्षङ्गणते सम्मजगुंसतु। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा। ॐ नमः सहमानाजनं याचनः याचनीनां पदये नमो नमः कुभाजन शङ्किने स्तेनानां पदये नमो नमो शङ्करेशनां पदये नमो नमो वञ्चदेव वञ्चदे स्थानूनां पदये नमो नमो राजारण्यानां पदये नमो नमः शृगाविभ्यो गृहानुदभ्यो पदये नमो नमो समद्भ्यो नक्तञ्जलद्भ्रग्रन्थानां पदये नमो नमो श्रीशने गिरिजराजकुलुञ्जानां पदये नमो नमः ईशमद्भ्यो धन्वाविभ्यश्च वो नमो नमः आतन्वानेभ्यः वो नमो नमः आगच्छद्भ्यो विदुभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च ज्ञानेभ्यश्च वो नमो नमः समद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो भावद्भ्यश्च वो नमो नमः सभाभ्यश्च भावनिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वनिभ्यश्च वो नमः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वः ॐ भावेरवी गङ्गादत्तादसरस्वती वीरपत्नी व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः हरेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेभ्यश्च वो नमो नमस्तक्षत्रोर्भ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुण्यिष्टेभ्यो विधानेभ्यश्च वो नमो नमः इषुभ्यो वो नमो नमो मृगजेभ्यः फणिभ्यश्च वो नमो नमः श्वभ्यः श्रवणिभ्यश्च वो नमः। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वः ॐ मावीरवी कन्यादत्तादसरस्वती ॐ नमो भवाय रुद्राय नमः शर्वाय परशवये नमो नीलग्रीवाय धृतिगन्धाय नमः कवचने चतुर्दशेशाय नमः सहस्राक्षाय नमो गिरिशाय नमो नमो मेघष्टमाय देशमते नमो ह्रस्वाय नमो वनाय नमो बृहते नमो ऋषीजते नमो वृद्धाय नमो अग्रिजाय प्रथमाय नमः आशवेजाय जराय नमः शीघ्राय रथीभ्याय नमः ऊर्म्याय नमः नमः स्रोतस्याय गद्दीप्याय। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वः ॐ मावीरवी कन्यायुक्तायुस्तुरस्पति वीरपत्नी ज्ञाभिरक्षत्रकोशरणकोशरोषादराधर्षङ्कृते। ॐ नमो ज्येष्ठाय कनिष्ठाय नमः पूर्वजाय च परजाय नमो मध्यमाय च नमो जघन्याय बुद्धिजाय नमः शोभ्याय च प्रजहर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च खल्याय च नमो मन्याय च गच्छाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च शतधाय च नमः सूराय च नमो वर्मिणे च वरूथिने च नमो बिल्मिणे च कवचने च नमः श्रुताय च श्रुतसेनाय च। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ मावीरवी कन्यात्वादुस्तरस्पति ॐ नमो दुभ्याय च हन्याय च नमो धष्टवे च प्रभुषाय च नमो दूताय च प्रहिताय च नमो निशङ्किने च धमते च नमस्ते कृष्णे च वेदाय धने च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः कार्याय च नीत्याय च नमः वैसन्ताय च नमः कूप्याय च भट्याय च नमो वश्याय च भक्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रिजाय च रत्याय च नमो वात्याय च नीत्याय च नमो वास्तव्याय च वास्तुपाय च। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वः ॐ मावीरवी कन्यायुक्तायुस्तरस्पति वीरपत्नी गिराधिरक्षत्रकोशरणकोशजोषादुराधर्षङ्गणते शर्मजकोशज। ॐ नमः सोमाय च। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ पावीरवी कन्यायुक्तायुस्तरस्पति वीरपत्नी धियन्धात् ज्ञाभिरक्षत्रकोशरणकोशजोषादुराधर्षङ्गणते शर्मजकोशज। ॐ नमः रुद्राय च। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ पावीरवी कन्यायुक्तायुस्तरस्पति वीरपत्नी धियन्धात् ज्ञाभिरक्षत्रकोशरणकोशजोषादुराधर्षङ्गणते शर्मजकोशज। ॐ नमः प्राम्राय च भृणाय च। ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ। स्वः ॐ पावीरवीघन्यादित्ताजः सरस्वती वीरपत्नी धिगन्धात् ज्ञाभयच्छत्रकोशरणकोशदोषादराधर्षण्प्रभते धर्मजगोदर ॐ नमः शङ्कादिपशुपतये च ॐ स्वः ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ पावीरवीघन्यादित्ताजः सरस्वती वीरपत्नी धिगन्धात् ज्ञाभयच्छत्रकोशरणकोशदोषादराधर्षण्प्रभते धर्मजगोदर ॐ नमः उग्राय च धीमाय च ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ मावीरवी कन्यादत्तादत्तरस्वती वीरपत्नी धियन्धात् नाभिरक्षत्रकोशरणकोशदोषादुराधर्षङ्कृते सर्वजगोदर ॐ नमो अग्रे वधाय च दूरे वधाय च ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ मावीरवी कन्यादत्ताद सरस्वती वीरपत्नी धियन्धात् नाभिरक्षत्रकोशरणकोशदोषादुराधर्षङ्कृते सर्वजगोदर ॐ नमो हन्ते दहनीयते च ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ पावीर्वी कन्यादत्तादत्तवत्पति धियन्धात् नाभिरक्षत्रकोशरणकोशदोषादुराधर्षङ्कृते सर्वजगोदर ॐ नमो वृक्षेभ्यो हरिकेशेभ्यः ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ पावीर्वी कन्यादत्तादत्तवत्पति धियन्धात् नाभिरक्षत्रकोशरणकोशदोषादुराधर्षङ्कृते सर्वजगोदर ॐ नमः ताराय ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ चित्रादिच्छरस्वती वीरपत्नी धियन्धात् नाभिरक्षत्रकोशरणकोशदोषादुराधर्षङ्कृते सर्वजगोदर ॐ नमः शम्भवे च ॐ स्वाहा ॐ भुवः ॐ भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वाहा ॐ पावीरवी कन्यादत्तादत्सरस्वती धियन्धात्।